पितृभ्यो नमः। प्रिय दोस्तों, पितृपक्ष का समय चल रहा है और यह समय हमारे पूर्वजों के स्मरण करने, उनकी कृपा और आशीर्वाद पाने का अवसर है। शास्त्रों में कहा गया है कि पितरों की संतुष्टि से ही देवता प्रसन्न होते हैं और देवताओं की प्रसन्नता से जीवन में हर प्रकार की सिद्धि और सफलता प्राप्त होती है। उनकी कृपा से ही कुल का वैभव, घर की सुख शांति और जीवन की स्थिरता बनी रहती है। भक्तों, पितृपक्ष के इस अवसर पर पितृकुल रक्षा स्तोत्र का 11 पाठ पितरों को तृप्त करता है, पितृदोष का नाश करता है और परिवार पर आई हर संकट, हर विपत्ति को दूर करता है। ध्यान रहे मित्रों, अगर आपके घर परिवार में अकाल मृत्यु, रोग, दरिद्रता या निरंतर संकट दिखाई दे तो यह संकेत है कि आपके पितृ असंतुष्ट हैं और उन्हें तृप्ति की आवश्यकता है। ऐसे में श्राद्ध तर्पण आदि क्रिया करने के साथ ही साथ यदि पितृकुल रक्षा स्तोत्र का प्रतिदिन 11 पाठ किया जाए तो यह हमारे पितरों को तृप्त करता है, पितृदोष का नाश करता है और परिवार पर आई हर विपत्ति, हर संकट को दूर करता है। तो आइए पितृपक्ष के इस अवसर पर हम पितृकुल रक्षा स्तोत्र के माध्यम से अपने पितरों का आशीर्वाद प्राप्त करें और अपने कुल को दिव्य सुरक्षा प्रदान करें। तो चलिए हम इस स्तोत्र का श्रवण करते हैं। बोलिए, ओम पितृभ्यो नमः। पितृकुल रक्षा स्तोत्र। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितम्। येषां कृपा बलाद्धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजी महायस ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते। ऋणत्रय विमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपा बलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्च पराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च। यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे। तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं। श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः तेषां कृपा प्रसादेन सर्वसिद्धिर्विनिश्चितम्। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते पितरस्ते सदा रक्षा प्रीणन्या श्रद्धया ध्रुवम्। नमः कुलोद्भवेशाय। नमः पितृपदायिने। नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्तिसमन्वितः पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः। कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपा बलाद्धर्मः सत्यं श्रद्धा च वर्धते। ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजी महायस। ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः। कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं। तेषां कृपा बलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च। यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे। तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे। पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः। तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं। श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः। तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितं। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते। पितरस्ते सदा रक्षा प्रीणन्या श्रद्धया ध्रुवं। नमः कुलोद्भवेशाय नमः पितृपदायिने। नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्तिसमन्वितः पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः। कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपा बलाद्धर्मः सत्यं श्रद्धा च वर्धते। ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजे महायस। ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः। कुलस्य मङ्गलं कुर्युः सङ्कटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं। तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च। यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे। तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे। पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः। तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं। श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः। तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितं। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते। पितरस्ते सदा रक्ष्या प्रीणन्या श्रद्धया ध्रुवं। नमः कुलोद्भवेशाय नमः पितृपदायिने। नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं। गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्तिसमन्वितः। पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः। कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपाबलात् धर्मः सत्यं श्रद्धा च वर्धते। ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजे महायस। ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः। कुलस्य मङ्गलं कुर्युः सङ्कटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं। तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च। यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे। तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे। पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः। तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं। श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः। तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितं। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते। पितरस्ते सदा रक्षा प्रीणन्या श्रद्धया ध्रुवं। नमः कुलोद्भवेशाय नमः पितृपदायिने। नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं। गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्तिसमन्वितः। पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः। कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपाबलाद्धर्मः सत्यं श्रद्धा च वर्धते। ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकारप्रियां नित्यं स्वधा भोजी महायस। ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः। कुलस्य मङ्गलं कुर्युः सङ्कटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं। तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं। पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च। यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे। तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे। पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः। तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितं। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते पितरस्ते सदा रक्ष्या प्रीणन्या श्रद्धया ध्रुवम्। नमः कुलोद्भवेशाय नमः पितृपदायिने नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्तिसमन्वितः पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपाबलाद्धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकारप्रियां नित्यं स्वधा भोजी महायस ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः कुलस्य मङ्गलं कुर्युः सङ्कटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितं। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते पितरस्ते सदा रक्ष्या प्रीणन्या श्रद्धया ध्रुवम्। नमः कुलोद्भवेशाय नमः पितृपदायिने नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः। पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः। कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितम्। येषां कृपाबलाद्धर्मः सत्यं श्रद्धा च वर्धते। ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजी महायस। ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः। कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं। तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं। पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च। यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे। तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे। पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः। तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं। श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः। तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितं। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते। पितरस्ते सदा रक्षा प्रीणन्या श्रद्धया ध्रुवं। नमः कुलोद्भवेशाय नमः पितृपदायिने। नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं। गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः। पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः। कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपाबलाद्धर्मः सत्यं श्रद्धा च वर्धते। ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजी महायस। ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः। कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च। यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे। तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे। पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः। तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं। श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः। तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितं। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते। पितरस्ते सदा रक्षा प्रीणन्या श्रद्धया ध्रुवं। नमः कुलोद्भवेशाय नमः पितृपदायिने। नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं। गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्तिसमन्वितः। पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः। कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपाबलाद्धर्मः सत्यं श्रद्धा च वर्धते। ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकारप्रियां नित्यं स्वधा भोजी महायस। ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थिताः। कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं। तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च। यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे। तेषां प्रसादमात्रेण। सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं। श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितम्। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते पितरस्ते सदा रक्ष्या प्रीणन्या श्रद्धया ध्रुवम्। नमः कुलोद्भवेशाय नमः पितृपदायिने नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्तिसमन्वितः पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः। कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितम्। येषां कृपाबलाद्धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकारप्रियां नित्यं स्वधा भोजी महायस ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः कुलस्य मङ्गलं कुर्युः सङ्कटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्च पराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च। यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं। श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितम्। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते। पितरस्ते सदा रक्षा प्रीणन्या श्रद्धया ध्रुवम्। नमः कुलोद्भवेशाय नमः पितृपदायिने। नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्तिसमन्वितः पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः। कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितम्। येषां कृपा बलाद्धर्मः सत्यं श्रद्धा च वर्धते। ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजी महायस। ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः। कुलस्य मङ्गलं कुर्युः सङ्कटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं। तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च। यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे। तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे। पितृदोषप्रशान्ताय पितॄणां पावकाय च। येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः। तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं। पितॄणां दर्शनादेव रोगशोकविनाशनं। आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं। श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः। तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितं। नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः। कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक। येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते। पितरस्ते सदा रक्षा प्रीणन्या श्रद्धया ध्रुवम्। नमः कुलोद्भवेशाय नमः पितृपदायिने। नमस्ते लोकनाथाय नमस्ते पितृविग्रहे। पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः। यः पठेत् प्रातरुत्थाय श्रद्धा भक्तिसमन्वितः पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः।